महांदो आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यणाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजागते तस्य धीराः परिजानन्ति योन्यो मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मं जनयन्तः देवाग्रेदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा संवशे क्रीश्चरे लक्ष्मीश्चवत्रयौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्याप्तो इष्टं मनिषाण अमं मनिषाण सर्वं मनिषाण ॐ शान्तिः